सम्यक्। अभ्यासं कृतवन्तः सर्वे गृहे? आम्, उत्तरं न आगच्छति। आम् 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 सम्यक् सम्यक्। अनन्तरं प्रायः सुमना भगिनी भवतां किं वदामः, प्रश्नाः स्युः। भगिनी सूचितवती स्यात् प्रश्नः अथवा समाधानम् इत्यादिकम्। आम् आम् महोदय, पुनस्मरणमपि कृतवन्तः। सम्यक् सम्यक् सम्यक्। तर्हि वयम् अग्रे किञ्चित् पठामः। तत्र इदानीं तु कदा इति अभवत् किल, कुत्र कदा, न कदा इति न अभवत्। इदानीं न बहुवचने एकवचनं बहुवचनं तत्र स्मः। तत्र एकवचनम्। उत्तमम् उत्तमम्। अस्तु, सो एकवचनं बहुवचनं तत्र पुनः एकवारं तत् कुर्मः, अस्तु वा? अहं केवलं तत्र कानिचन वस्तूनि नामानि वदामि, एकवचने वदामि, भवन्तः बहुवचने सर्वे वदन्तु, अस्तु वा? चषकः, दीपः, दीपः, वृक्षः, चमसः, कण्डोलः, कण्डोलाः, कण्डोलाः, छात्रः, पुरुषः, बालकः, बालकाः, सैनिकः, सचिवः, अध्यापकः, बालः, बालाः, ग्रामः, देशः, तथैव बालिका, बालिका, बालिकाः, उत्पीठिका, जवनिका, जवनिका, वार्तापत्रिका, कुञ्चिका, पाञ्चालिका, छात्रा, छात्राः, छात्रः, शिक्षिका, अध्यापिका, अध्यापिकाः, तथैव नदी, नद्यः, नदी, नद्यः, नदी, लेखनी, लेखन्यः, लेखन्यः, घटी, अंकनी, कूपी, कूपी, कूप्यः, दूरवाणी, दूरवाण्यः, दर्वी, दर्व्यः, तथैव वाहनं, वाहनानि, वाहनं, वाहनानि, वाहनं, गृहं, गृहाणि, द्वारं, द्वाराणि, यानं, यानानि, विमानं, पुष्पं, फलं, फलानि, कन्दुकं, उपनेत्रं, तिलकं, तिलकं नास्ति, तिलकं, तिलकानि, तिलकानि, नगरं, मन्दिरं, मन्दिराणि, तथा यथा
अस्माकं चत्वारि पदानि सन्ति किल प्रतिनिधि रिप्रेजेंटेटिव पदानि रामः रामाः सीता सीताः जानकी जानक्यः जानक्याः न जानक्यः जानक्याः इति भिन्नं पदं जानकी अस्ति जानक्याः पतिः रामः तद् भिन्नं पदं जानक्यः इति बहुवचनम् अथवा जानकी जानक्यः वाहनं वाहनानि सो तत्र अस्माकं अभ्यासपुस्तकं तत्र सेक्शन 1.3 पश्यामः सेक्शन 1.3 सेक्शन 1.3 पेज 6 अथवा सेक्शन 4.1 पेज स्मृतवान् तत्र 18 सेक्शन 1.3 4.1 अस्तु वा शीघ्रं वदामः अत्र पदानि सन्ति एकैकं पदम् अहं वदामि वयं सर्वे बहुवचनरूपाणि वदामः अस्तु वा कमला भगिनी दर्पणः दर्पणाः दर्पणः दर्पणाः राम अस्तु वा राहुल पादत्राणं भवन्तः अभ्यासपुस्तकं मा पठन्तु मा पश्यन्तु मां पश्यन्तु मां शृण्वन्तु अस्तु वा अन्यत् किमपि मा कुर्वन्तु अहं पश्यामि तत् अनन्तरं केवलं भवतां रेफरेन्स् निमित्तम् उक्तवान् भवन्तः पुस्तकं मा उद्घाटयन्तु पुस्तकं मा पठन्तु मां पश्यन्तु मां शृण्वन्तु उत्तरं वदन्तु अस्तु वा पादत्राणं पादत्राणि राहुल पाद क्या न मम अहं श्रूयते वा मम ध्वनिः पादत्राणि पादत्राणानि पादत्राणानि तत्र वाहनं वाहनानि वाहनानि पादत्राणं पादत्राणानि तत्र राज जवनिका जवनिकाः पुस्तकं मा पश्यन्तु मां शृण्वन्तु तावदेव तत् पर्याप्तं डोंट लुक एट द बुक लुक एट मी एंड हियर मी एंड से अहं पश्यामि किमर्थम् इत्युक्ते पुनः एतासां कृते अभ्यासः भवति भवतां कृते अस्तु वा अश्विनी भगिनी मापिका मापिकाः वाणी भगिनी मञ्चः मञ्चाः पुनः एकवारं रामः सर्वे वदन्तु रामः रामाः मञ्चः रामः मञ्चः मञ्चाः रामः रामाः अस्तु वा सीता सीताः सीता सीताः जानकी जानक्यः वाहनं वाहनानि अस्तु वा तत्पर्याप्तम् अन्यत् किमपि न आवश्यकं डोंट लुक एट द बुक दिस फोर थिंग्स दैट्स ऑल रामः रामाः सीता सीताः जानकी जानक्यः वाहनं वाहनानि तत्पर्याप्तं चारु भगिनी वातायनं वातायनानि सम्यक् सुदीप द्विचक्रिका द्विचक्रिकाः अर्चना पुष्पाधानी पुष्पादानि धान्यः पुष्पाधान्यः सिरि मण्डपः मण्डपाः सम्यक् राम सीवनयन्त्रं सीवनयन्त्राणि सम्यक् उत्तमं रश्मि हैफै ददातु राम महोदयाय सम्यक् उत्तमं रश्मि निधानिका निधानिकानि निधानिकाः सीता सीताः निधानिका निधानिकाः अनुपा माला
मालाः आर्य किल बालिकायाः नाम आर्य आर्य विद्युद्दीपः विद्युद्दीपाः सम्यक् वाव् विशाल कङ्कतं कंकतानि सम्यक् संजीव जवनिका जवनिकाः काव्य पाञ्चालिका पाञ्चालिकाः सिन्धु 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 भगिनी दूरवाणी दूरवाण्याः दूरवाण्यः वाण्यः दूरवाण्याः इत्युक्ते किञ्चित् भिन्नं उदाहरणं दूरवाणी अस्ति दूरवाण्याः ब्राण्ड् सैम्संग् तद् भिन्नं दूरवाण्याः दीर्घ दूरवाण्याः इति वदामः भिन्नं पदं भिन्नः अर्थः दूरवाण्यः इति वदामः दूरवाणी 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 दूरवाण्यः दूरवाण्यः विधुर अपि वदति वा நீ சொல்றியா ட்ரை பண்றியா கேக்குறா பாரு अस्तु भावचित्रं भवती एव वदतु सिन्धु भावचित्रं प्राम्प्ट् करोतु भावचित्राः சொல்லு இங்க பாத்து भावचित्राणि भावचित्राणि சொல்லு இங்க பாத்து भावचित्राणि சொல்லு they are asking you अस्तु सः उक्तवान् इति चिन्तयामः उत्तमं भावचित्राणि दिनेश महोदय यानपेटिका ज्ञानपीठिकाः अस्तु श्रेयस मापिका पुनः मापिकाः उत्तमं कमला भगिनी कर्तरी कर्तरीः कर्तर्यः कर्तय्यः किं करणीयं कर्तय्य जानकी ई अस्ति किल ई कर्तय्यः गच्छतु जानक यः कर्तरी ई गच्छतु कर्तर्यः कर्तर् एकक्षणं कर्तर् यः कर्तर्यः दूरवाणी ई दूरवाण् यः दूरवाण्यः अवगतम् पुनः वदतु कमला भगिनी कर्तरी कर्तर्यः कर्तर्यः उत्तमं राहुल महोदय चषकः चषकाः राज महोदय करण्डकः करण्डकाः अश्विनी भगिनी स्थालिका स्थालिकाः अनुपमा भगिनी आधानिका आधानिकाः उत्तमं वाणी भगिनी बाष्पास्थाली क्षमतां बाष्पस्थाली बाष्पस्थाल्यः सम्यक् सुदीप चमसः चमसाः चमसाः अर्चना पात्रं पात्राः पात्राणि पात्रं पात्राणि सिरि छुरिका छुरिकाः उत्तमं राम अनिलचुल्ली अनिलचुल्यः तत्र अनिलचुल्लिः अपि सम्यक् अस्ति अनिलचुल्ली अपि सम्यक् तत्र वयं तु किं वदामः अत्र पुस्तके तु अनिलचुल्लिः इति अस्ति वयम् अनिलचुल्ली इति स्वीकुर्मः अनिलचुल्यः अस्तु रश्मि भगिनी कूपी कूप्यः आर्ये घटः आर्य अनम्यूट आर्य घटः घटाः उत्तमं विशाल मिश्रकं मिश्रकानि उत्तमं मिश्रकाणि तत्र संजीव छुरिका किम् उक्तवान् अग्निपेटिका अग्निपेटिकाः काव्य द्रोणी द्रोण्यः सिंधु भगिनी वेल्लनी वेल्लनी
वेल्लानि वेल्लन्यः वेल्लन्यः ओके वेल्लनी ई वेल्लन् यः वेल्लन्यः वेल्लन्यः महिलानाम् आयुधं वेल्लनी पन्थानः पन्थानाः वाणी भगिनी पेशकम् भिक्षकाणि पेशकाणि sorry can you say that again sir पेशकम् पेशकम् पेशकं पेशकाणि सम्यक् चारु भगिनी सिक्थवर्तिका सिद्धवतिकाः सम्यक् दिनेश महोदय चषकाधानी चषकाधान्यः सुमना भगिनी भवत्याः कृते अपि एकं दर्वी दर्व्यः सम्यक् सो अस्मिन् सप्ताहे भवन्तः किं कुर्वन्तो सेक्शन 1.3 सेक्शन 4.1 एतत् सेक्शन द्वयम् अस्ति किल यानि तत्र पदानि सन्ति तद् बहु उपयोगिनी भवन्ति सर्वदा तत्र किमर्थम् इत्युक्ते उदाहरणम् एकवचनं बहुवचनम् अथवा भिन्नानि रूपाणि पूर्वं वयं पठितवन्तः रामः रामस्य सीता सीतायाः जानकी जानक्याः वाहनं वाहनस्य तथा दर्पणः दर्पणस्य जवनिका जवनिकस्य जवनिकायाः जवनिकायाः यदा वयं नूतनं पठामः पूर्वं यत् पठितवन्तः न विस्मरामः रामः रामस्य सीता सीतायाः रामः अस्ति रामस्य पिता दशरथः सीता अस्ति सीतायाः पुत्रः लवः जानकी अस्ति जानक्याः श्वश्रूः कौसल्या कौसल्या उदाहरणं श्वश्रूः कौसल्या जानकी जानक्याः वाहनमस्ति वाहनस्य ब्रांड BMW किमपि तथा दूरवाणी अस्ति दूरवाण्याः चार्ज नास्ति सो रामः रामस्य तथा रूपाणि तद् कृपया कुर्वन्तु अस्तु वा सो वयं सूचयामः गृहपाठः कः इति अस्मिन् सप्ताहे भवन्तः किं कुर्वन्तु सेक्शन 1.3 and section 4.1 तत्र प्रति पदं स्वीकृत्य एवं रूपाणि दर्पणः दर्पणस्य जवनिका जवनिकायाः कर्तरी कर्तर्याः वाहनं वाहनस्य इति तत्र रूपद्वयम् अभवत् दर्पणः इति एकं रूपं दर्पणस्य इति द्वितीयं रूपं तथैव इतोपि एकं रूपं वयं पठितवन्तः उदाहरणं कुत्र अस्ति उदाहरणम् अर्चकः अस्ति अर्चकः पठितवन्तः किल भगिनी कुत्र तद् अभवत् वा न महोदय न अभवत् वा ओहो ओ तद् न अभवत् वा समयस्य विषये केवलं एकवचनं बहुवचनं तदेव अभवत् अनन्तरं कति इत्यादिकं न अभवत् अस्तु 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 तर्हि तर्हि चिन्ता मास्तु क्षम्यतां सो दर्पणः दर्पणस्य कति पठितवन्तः सो दर्पणः दर्पणस्य इति एकं रूपं इदानीं तु नूतनं रूपं बहुवचनरूपं दर्पणः दर्पणाः जवनिका जवनिकाः कर्तरी कर्तर्यः पादत्राणं पादत्राणानि एवं भिन्नानि रूपाणि वयं पठामः अस्तु वा अहं वा तु सुमना भगिनी वा वयं सूचयामः वाट्साप् ग्रूप् मध्ये कः गृहपाठः कथम् अभ्यासः करणीयः इति तथा कुर्वन्तु परन्तु सेक्शन 1.3 and 4.1 these two sections पुनः पुनः तत्र उपयोगाय द्वयमपि भवति अस्तु अग्रे सरामः
संस्कृतवर्गः संस्कृतवर्गे कति जनाः सन्ति संस्कृतवर्गे 18 प्लस 2 विंशतिः जनाः सन्ति संस्कृतवर्गे कति जनाः सन्ति 20 जनाः अस्ति संस्कृतवर्गे 20 जनाः 20 जनाः सन्ति संस्कृतवर्गे कति पुरुषाः सन्ति 1 2 3 4 5 6 7 8 9 9 पुरुषाः सन्ति कति पुरुषाः सन्ति नव पुरुषाः सन्ति नव पुरुषाः सन्ति पुरुषाः न पुरुषाः नव सन्ति पुरुषाः सन्ति कति महिलाः सन्ति 11 11 महिलाः सन्ति आर्या अपि महिला सिरि अपि महिला 11 महिलाः सन्ति 11 महिलाः सन्ति इदानीं कति इति प्रश्नः अस्तु वा किमपि वदामः तत्र उदाहरणं मनसि यदागच्छति तथा दीपः दीपाः अथवा वृक्षः वृक्षाः आसन्दः आसन्दाः केवलं 5 6 7 8 9 10 किमपि तथा संख्यां स्वीकुर्मः परन्तु 5 तदुपरि भवतु अस्तु वा उत्तरम् उदाहरणं सुमना भगिनी कति आसन्दाः सन्ति 9 आसन्दाः सन्ति सुमना कमला कति दीपाः सन्ति कमला भगिनी 5 दीपाः सन्ति उत्तमं कमला राहुल कति इति प्रश्नः कति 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 पुरुषाः सन्ति कति पुरुषाः सन्ति राहुल नव पुरुषाः सन्ति मनसि यद् पदम् आगच्छति तस्य पदस्य बहुवचनरूपं स्वीकुर्मः कति इति प्रश्नः सन्ति इति क्रियापदम् अस्तु वा राहुल राज कति पुस्तकं सन्ति पुस्तकानि सन्ति कति पुस्तकानि सन्ति राज 9 पुस्तकानि सन्ति सो उत्तरमपि बहु सुलभं तत्र किमस्ति प्रश्नः किं भवति कति पुस्तकानि सन्ति प्रश्ने पदत्रयमस्ति कति पुस्तकानि सन्ति इति कति इति अस्ति किल तद् निष्कासयन्तु तत्र किमपि योजयन्तु 5 6 7 8 9 10 11 किमपि कापि संख्या योजयामः कामपि संख्यां योजयामः अनन्तरं यत् उदाहरणं राहुल महोदय पृष्टवान् कति पुस्तकानि सन्ति सो कति इति प्रश्नः प्रश्नार्थकपदं निष्कासयामः 5 पुस्तकानि सन्ति 7 पुस्तकानि सन्ति अवगतं राज अश्विनी कति कूप्यः सन्ति उत्तमं कति कूप्यः सन्ति 7 कूप्यः सन्ति अश्विनी विशाल कति दूरवाणी सन्ति दूरवाण्यः सन्ति कति दूरवाण्यः सन्ति 10 दूरवाण्यः सन्ति विशाल आर्य कति वृक्षाः सन्ति वृक्षाः सन्ति एनी नंबर 4 वृक्षाः सन्ति आर्य यू वेंट इनटू द फ्यूचर चत्वारि मास्तु 5 6 7 तथा वदतु you went into the future don't say 4 or less 5 or more पुनः विशाल कति वृक्षाः सन्ति 5 अथवा 6 7 10 किमपि 7 वृक्षाः सन्ति
हाँ उत्तमं सम्यक् आर्या अनुपा It's a question. I have to ask. वृक्षः न वृक्षः मास्तु अन्यत् किमपि उदाहरणम् उपनेत्राणि कति गति उप्राणि सन्ति सन्ति उपनेत्राणि पुनः पृच्छतु आर्या गति उपनेत्राणि सन्ति हाँ सम्यक् तत् अनुपा तत् उपनेत्राणि सन्ति अनुपा सुदीप कति मार्जन्यः सन्ति हाँ सम्यक् दश मार्जन्यः सन्ति सुदीप अर्चना कति वातायनानि सन्ति 9 वातायनानि सन्ति हाँ अर्चना सिरि कति पात्रं सन्ति हाँ भगिनी भगिनी कटीन कति तकार ता थ त कति कति हाँ कति पात्राणि पात्रं न बहुवचने पात्राणि प्रश्नः कति इति प्रश्नः सर्वदा बहुवचने भवति अस्तु वा आङ्ग्लभाषया अपि तथैव किल हाउ मेनी आर् देर् इति पृच्छामः यदा कदापि हाउ मेनी इस् देर् इति पृच्छामः वा न पृच्छामः हाँ तथा संस्कृत भाषायामपि सर्वदा किं पृच्छामः कति सन्ति बहुवचने पुनः पृच्छतु कति पात्राणि सन्ति 6 पात्राणि सन्ति सिरि राम कति उपनेत्राणि सन्ति उपनेत्राणि 10 उपनेत्राणि सन्ति she didn't complete the question पुनः सिरि कति उपनेत्राणि सन्ति 10 उपनेत्राणि सन्ति उत्तमं राम लक्ष्मी कति द्वाराणि सन्ति 7 द्वाराणि सन्ति उत्तमं रश्मि संजीव कति वाहनानि सन्ति 16 वाहनानि सन्ति उत्तमं संजीव काव्य कति लेखन्यः सन्ति 16 लेखन्यः सन्ति उत्तमं काव्य श्रेयस कति नद्यः सन्ति 6 नद्यः सन्ति श्रेयस दिनेश कति टोपिकाः सन्ति अस्तु टोपिका वा शिरस्त्राणि सन्ति दिनेश महोदय 12 टोपिकानि सन्ति 12 शिरस्त्राणि सन्ति शिरस्त्रं शिरस्त्राणि दिनेश महोदय सिंधु कति मण्डपाः सन्ति कति तकार कति कटिन टकारः न तकारः न तकारः कति मण्डपाः सन्ति 12 मण्डपाः सन्ति हाँ सम्यक् तो पटेल महोदय पटेल ट अत्र त तकारः सिंधु वाणी कते पुष्पकाणि सन्ति कते पुष्पाणि सन्ति 13 पुष्पाणि सन्ति 13 पुष्पाणि सन्ति उत्तमं वाणी चारु कति कूप्यः सन्ति
पञ्चकूप्यः सन्ति। चारु सुमना। कति घट्यः सन्ति? 10 घट्यः सन्ति। सुमना गोविंद हिंट वर्ड शिक्षकः। कति शिक्षकाः सन्ति? एकः शिक्षकः अस्ति। एकः शिक्षकः अस्ति। प्रश्नः तु बहुवचने कति शिक्षकाः सन्ति, उत्तरम् एकवचने भवति एकः शिक्षकः अस्ति। सुमना भगिनी कति शिक्षिकाः सन्ति? भवती शिक्षिका। एका शिक्षिका अस्ति। हाँ, एकः शिक्षकः अस्ति, एका शिक्षिका अस्ति। अस्तु वा? विशाल महोदय भवतः कति बालिकाः? एका बालिका अथवा इतोपि बालिकाः सन्ति भवतः? कति बालिकाः? आर्या युवर डॉटर? आर्या। हाँ, कति बालिका पुत्र्यः सन्ति? एका पुत्री अथवा पुत्रीद्वयम्? एका पुत्री। अस्तु विशाल महोदय कति पुत्र्यः सन्ति? एका पुत्री अस्ति। एका पुत्री अस्ति। अर्चना भगिनी भवत्याः एका एव पुत्री? एका। कति पुत्र्यः सन्ति? एकाः पुत्री। एका पुत्री सन्ति। अस्ति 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 अस्ति। हाँ, पुनः कति पुत्र्यः सन्ति? एका पुत्री अस्ति। हाँ, एका पुत्री अस्ति। हाँ, सम्यक् सम्यक्। जोक् रूपेण पृच्छामि, अन्यथा मा चिन्तयतु राम महोदय। कति पत्न्यः सन्ति? एका पत्नी किल रश्मि भगिनी? एकः पत्नी अस्ति। अस्तु, तस्य नाम अपि राम एव अस्ति। एकपत्नीव्रतः। अस्तु, एकः शिक्षकः अस्ति, एका शिक्षिका अस्ति। मित्रम्, एकं मित्रम् अस्ति अथवा एकं वाहनम् अस्ति, एकं पुष्पम् अस्ति, एकं मन्दिरम् अस्ति, एकं नगरम् अस्ति। सो एकः एका एकं। यदा एकम् इति उत्तरं भवति तदा लिङ्गभेदः। 5 6 7 8 9 तत्र लिङ्गभेदः नास्ति। 5 पुरुषाः सन्ति, 5 महिलाः सन्ति, 5 वाहनानि सन्ति, 5 5 5 भेदः नास्ति। परन्तु एकमिति संख्या तदा एकः शिक्षकः अस्ति, एका शिक्षिका अस्ति, एकं पुस्तकम् अस्ति। लिङ्गभेदः एकः एका एकम्। अस्तु वा? इदानीम् अभ्यासं कुर्मः। अहं किमपि पृच्छामि, उत्तरं सर्वदा लिङ्गानुसारम् एकमित्येव उत्तरं भवेत्। उदाहरणं दर्पणः। सर्वे वदन्तु कति दर्पणाः सन्ति? एकः दर्पणः अस्ति। एकः दर्पणः अस्ति। कति वृक्षाः सन्ति? एकः वृक्षः अस्ति। एकं न, एकः वृक्षः अस्ति। एकं न, एकः वृक्षः अस्ति। एकं न, एकः वृक्षः अस्ति। कति चषकाः सन्ति? उत्तमम् उत्तमम् उत्तमम्। कति चमसाः सन्ति? एकः चमसः अस्ति। उत्तमम्।
शिक्षिका कति शिक्षिकाः सन्ति एका एका शिक्षिका अस्ति एका शिक्षिका अस्ति हाँ उत्पीठिका अत्र एका एव उत्पीठिका अस्ति अस्तु वा कति उत्पीठिकाः सन्ति अस्ति जवनिका एका एव जवनिका अस्ति अत्र कति जवनिकाः सन्ति अस्ति एका जवनिका अस्ति सिरि बालिका इदानीं तु सिरि युवती इति चिन्तयामः केवलम् आर्य बालिका लघु बालिका इति चिन्तयामः कति बालिकाः सन्ति एका बालिका अस्ति सिरि युवती इति चिन्तयामः कति युवत्यः सन्ति एका युवती अस्ति कति दूरवाण्यः सन्ति एका दूरवाणी अस्ति एका दूरवाणी अस्ति कति लेखन्यः सन्ति एका लेखनी अस्ति कति कर्तर्यः सन्ति एका कर्तरी अस्ति कति उपनेत्राणि सन्ति एकम् उपनेत्रम् अस्ति कति छत्राणि सन्ति एकं छत्रम् अस्ति कति पुस्तकानि सन्ति पुस्तकम् अस्ति कति भावचित्राणि सन्ति एकं भावचित्रम् अस्ति कंकतं कति कंकतानि सन्ति कंकटं न कंकतं तकारः कंकणं कति कंकणानि सन्ति कंकणानि सन्ति संगणकं मम संगणकं कति संगणकानि सन्ति संस्कृतवर्गः एकः कति संस्कृतवर्गाः सन्ति एकः संस्कृतवर्गः अस्ति वा पुनः एकः एका एकं यदा संख्या द्वे इति भवति तदा द्वयमिति सफिक्स् योजयामः सुलभं भवति अस्तु वा द्वयमिति योजयामः कथम् उदाहरणम् आर्या बालिका सिरि बालिका कति बालिकाः सन्ति बालिका द्वयम् अस्ति रामः पुरुषः राहुलः पुरुषः पुरुषद्वयम् अस्ति अर्चना महिला रश्मि महिलाद्वयम् अस्ति द्वयमिति सफिक्स् योजयामः पुरुषद्वयम् लेखनी अस्ति लेखनी द्वयम् अस्ति कति लेखन्यः सन्ति लेखनी द्वयम् अस्ति राहुलः पुरुषः सुदीपः पुरुषः कति पुरुषाः सन्ति पुरुषद्वयम् अस्ति आर्या बालिका सिरि बालिका कति बालिकाः सन्ति बालिकाद्वयम् अस्ति
गंगा नदी अस्ति, यमुना नदी अस्ति, कति नद्यः सन्ति? नदीद्वयम् अस्ति। नदीद्वयम् अस्ति। नदीद्वयम् नदीद्वयम् अस्ति। मिनियापोलिस् इति नगरं, सेंट पॉल इति नगरं, कति नगराणि सन्ति? नगरं नगरं द्वयम् द्वयम् अस्ति। नगरं द्वयं न, नगरद्वयम् द्वयम्। अस्ति। नगरद्वयम् अस्ति। नगरद्वयम् अस्ति। टोयोटा वाहनं, हांडा वाहनं, वाहनद्वयं, कति वाहनानि सन्ति? वाहनद्वयम् अस्ति। वाहनद्वयम् अस्ति। राम महोदय, भवतः उपनेत्रं, मम उपनेत्रं, भवतः उपनेत्रं, मम उपनेत्रं, कति उपनेत्राणि सन्ति? उपनेत्रद्वयम् अस्ति। अस्ति वा? सो रामः रामद्वयं, सीतारामः कोदण्डरामः, रामद्वयं, रामः रामद्वयं, सीता सीताद्वयं, जानकी जानकीद्वयं, वाहनं वाहनद्वयं। राहुलः मम मित्रं, सुदीपः मम मित्रं, मित्रद्वयमस्ति। मित्रद्वयमस्ति। प्रश्नः तु बहुवचने, कति मित्राणि सन्ति? उत्तरं मित्रद्वयम् अस्ति। द्वयम् इति। अस्तु वा? इदानीं शीघ्रं, समयः नास्ति। तत्र किं वदामः? किमपि एकं पदं स्वीकुर्मः। दर्पणः, चषकः, वृक्षः, लेखनी, पुस्तकम्, उपनेत्रं, किमपि भवतु। एकवचने एकं वाक्यं वदामः, बहुवचने एकं वाक्यं वदामः। क्षम्यतां, बहुवचने न, द्वयमिति योजयित्वा वदामः। यथा उत्तरं द्वे इति भवति तथा। अस्तु वा? उदाहरणं, एकम् उपनेत्रम् अस्ति, उपनेत्रद्वयम् अस्ति, तथा। अस्तु वा? लिङ्गानुसारं तत्र एकः एका एकमिति तत्र भवति, परन्तु द्वयमिति भवति, तत्र तु द्वयमिति सफिक्स् भवति, अस्ति इति तत्रापि वदामः। अस्तु वा? उदाहरणं, एकम् उपनेत्रम् अस्ति, उपनेत्रद्वयम् अस्ति। सुमना भगिनी। एका दूरवाणी अस्ति, दूरवाणीद्वयम् अस्ति। राहुल। एकः चषकः अस्ति, चषकद्वय अस्ति। द्वयम् अस्ति। द्वयम् चषक। अस्ति। सुदीप। एका माला अस्ति, मालद्वयम् अस्ति। मालाद्वयम् अस्ति। मालाद्वयम् अस्ति। मालाद्वयम्। श्रेयस। Could you practice? श्रेयस, किमपि पदं वदतु प्रथमं। शिरस्त्राणद्वयम् अस्ति। एकं शिरस्त्रम् अस्ति, शिरस्त्रद्वयम् अस्ति। वाणी। एका कूपी अस्ति, कूपीद्वयम् अस्ति। उत्तमम्। अर्चना। हिंट सिरि। एकं घटः अस्ति, एकः घटः अस्ति, घटः अस्ति, घटः द्वयम् अस्ति। घटद्वयम् अस्ति, घटः द्वयं न, घटद्वयम् अस्ति। घटद्वयम् अस्ति। अर्चना, सारी सिरि। एकं मन्थानः अस्ति। एकः मन्थानः, मन्थानः एकः। एकः मन्थानः अस्ति, मन्थानः द्वयम् अस्ति। मन्थानः द्वयं न, मन्थानद्वयं, मन्थानः मन्थानद्वयं, विसर्गः तत्र न भवति। मन्थानद्वयं। पुनः वदतु। एकः मन्थानः अस्ति, मन्थानः मन्थानद्वयं। सि मन्थानः विसर्गः अस्ति, विसर्गः मास्तु। मन्थानद्वयं वदतु।
मन्थानद्वयम् अस्ति तत्र द्वयमिति द अल्पप्राण ध न द मन्थानद्वयम् अस्ति वदतु मन्थानद्वय अस्ति द्वयम् अस्ति अस्ति मन्थानद्वयम् अस्ति काव्य एकः पुत्रम् अस्ति पुत्रः एकः पुत्रः एकः पुत्रः अस्ति पुत्रद्वयम् अस्ति सम्यक् चारु एकः चषकः अस्ति चषकदानी द्वयम् अस्ति चषकद्वयम् अस्ति I was saying plate न एकः चषकः अस्ति चषकद्वयम् अस्ति चषकद्वयम् अस्ति because I want you to guys understand यदि एकमिति संख्या भवति किं वक्तव्यं द्वे इति संख्या भवति किं वक्तव्यम् इति सम्यक् उत्तमं कमला दर्पण एकः दर्पण अस्ति दर्पणद्वयम् अस्ति सम्यक् उत्तमं राम एका पाञ्चालिका अस्ति पाञ्चालिका द्वयम् अस्ति एका पाञ्चालिका एका रश्मि एकः वृक्षः अस्ति वृक्षद्वयम् अस्ति सम्यक् संजीव एकं वातायनम् अस्ति वातायनद्वयम् अस्ति सिन्धु एकः घटः अस्ति घटः द्वयम् अस्ति घटद्वयम् अस्ति घटद्वयम् अस्ति यदा द्वयमिति योजयामः तदा विसर्गः गच्छति घटद्वयम् अस्ति घटद्वयम् अस्ति पुनः रामः रामद्वयं रामः द्वयं न रामद्वयं सीता सुलभं सीताद्वयं जानकी जानकीद्वयं वाहनं वाहनद्वयं वाहनं द्वयं न वाहनद्वयं अनुप एकः शिक्षकः अस्ति शिक्षकद्वयम् अस्ति राज एकं पुस्तकम् अस्ति पुस्तकद्वयम् अस्ति अश्विनी एकं पुष्पम् अस्ति पुष्पद्वयम् अस्ति सम्यक् विशाल एकः वृक्षः अस्ति वृक्षद्वयम् अस्ति सम्यक् आर्य एका अंकनी अस्ति अंकनी द्वयम् अस्ति विशाल जी हाई फाई वाह उत्तमम् उत्तमं सम्यक् वाणी भगिनी भवती अभवत् वा I said already. Yeah, yes. So maybe somebody missing. Charu va? Charu bagini? Dinesh Mohoday. Dinesh Mohoday. एकः करदीपः अस्ति करदीपः द्वयम् अस्ति करदीपद्वयं यदा करदीपद्वयम् इति वदामः कदा करदीपः द्वयं न करदीपद्वयम् इति वदामः अस्तु वा करदीपद्वयं एवमेव तत्र यदा संख्या त्रीणि इति भवति यथा द्वयं तत्र त्रयमिति योजयामः रामः रामत्रयं परशुरामः बलरामः सीतारामः रामत्रयम् इति तथैव सीता सीतात्रयं जानकी जानकीत्रयम् उदाहरणं प्रयागः इति स्थानं गंगा नदी यमुना नदी गुप्तगामिनी सरस्वती नदी त्रयम् अस्ति त्रयमिति वदामः नदी त्रयम् तथैव वाहनं वाहनत्रयं टोयोटा वाहनं हांडा वाहनं सुबरू वाहनं वाहनत्रयं वाहनं त्रयं न वाहनत्रयं तथैव चत्वारि इति संख्या भवति तत्र चतुष्टयम् इति वदामः अनन्तरं पुनः पठामः अधुना केवलं
चतुष्टयमिति योजयामः सफिक्स् रूपेण यथा द्वयं त्रयं तथा चतुष्टयम् उदाहरणं वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदः वेदचतुष्टयम् अस्ति महाभारते दुष्टचतुष्टयं दुष्टाः शकुनिः दुर्योधनः दुःशासनः कर्णः दुष्टचतुष्टयम् अस्ति वेदचतुष्टयम् अस्ति दुष्टचतुष्टयम् अस्ति पूर्वं 80s पूर्वं भारते तु महानगरचतुष्टयं देहली कोलकाता मुम्बै चेन्नै इति अधुना तु बेङ्गळूरु भाग्यनगरम् इत्यादीनि नगराणि अपि सन्ति पूर्वं तु 4 महानगराणि नगरचतुष्टयम् अस्ति अस्तु वा सो तत्र 5 षट् 7 तत्र भेदः नास्ति 5 पुरुषाः सन्ति बहुवचने सर्वदा 5 पुरुषाः सन्ति 5 महिलाः सन्ति 5 नद्यः सन्ति 5 वाहनानि सन्ति एकमिति भवति तत्र लिङ्गभेदः एकः पुरुषः अस्ति एका महिला अस्ति एकं वाहनम् अस्ति यदा 2 अथवा 3 अथवा 4 इति भवति तत्र द्वयं त्रयम् अथवा चतुष्टयमिति सफिक्स् योजयामः वदामः यथा पुरुषद्वयम् अस्ति पुरुषत्रयम् अस्ति पुरुषचतुष्टयम् अस्ति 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 इति एकवचने भवति किमर्थं ग्रुप ऑफ 2 ग्रुप ऑफ 3 ग्रुप ऑफ 4 एकवचने भवति अस्तु वा 1 ग्रुप इति तथा तथैव महिलाद्वयम् अस्ति महिलात्रयम् अस्ति महिलाचतुष्टयम् अस्ति वाहनद्वयम् अस्ति वाहनत्रयम् अस्ति वाहनचतुष्टयम् अस्ति अस्तु वा अस्मिन् सप्ताहे पुनः अहं वा अथवा सुमना भगिनी वा वयं सूचयामः किमिति तत्र पुनः सेक्शन 1.3 and 4.1 दर्पणः एकः दर्पणः अस्ति कति दर्पणाः सन्ति एकः दर्पणः अस्ति दर्पणद्वयम् अस्ति पुनः कति दर्पणाः सन्ति दर्पणद्वयम् अस्ति पुनः प्रश्नः कति दर्पणाः सन्ति दर्पणत्रयम् अस्ति पुनः प्रश्नः कति दर्पणाः सन्ति दर्पणचतुष्टयम् अस्ति पुनः प्रश्नः कति दर्पणाः सन्ति 5 दर्पणाः सन्ति प्रति वस्तु एवं 5 प्रश्नाः 5 उत्तराणि अस्तु वा 1 to 5 तथा पुनः पुनः कुर्वन्तु कदाचित् किं भवति रिपिटेटिव् थिङ्ग् बोरिङ्ग् भवति परन्तु करणीयं तद् तदा एव तद् भवति सो तदर्थमेव भवन्तः उदाहरणं प्रभाते कति केचन प्रश्नाः मध्याह्ने अन्ये केचन प्रश्नाः सायङ्काले अन्ये प्रश्नाः तथा कुर्वन्तु अस्तु वा सो 1.3 and 4.1 1.3 मध्ये 20 वस्तूनि सन्ति सो 5 प्रश्नाः 5 उत्तराणि आहत्य 10 तत्र वाक्यानि भवन्ति सो 20 times 10 कति 200 200 वाक्यानि भवन्ति तथा 4.1 200 आहत्य टोटल 400 सेंटेंसेस सो अस्मिन् सप्ताहे कुर्वन्तु अस्तु वा कुर्वन्ति सुलभं तत्र it hardly takes 30 minutes for the whole week 400 sentences in 30 minutes you can finish अस्तु वा अस्तु अत्र विरमामः समयः अपि गतः एतत् सुभाषितम् अभवत् वा पुस्तकस्था तु या विद्या इति अभवत् न अभवत् अस्तु एकं सुभाषितं वदामि श्रुत्वा गच्छामः निमिषत्रये पुस्तकस्था तु या विद्या परहस्तगतं धनं कार्यकाले समुत्पन्ने न सा विद्या न तद्धनम् इति सुभाषितम् सो इत्युक्ते किं पुस्तकस्था तु या विद्या पुस्तके अस्ति विद्या सर्वम् अस्ति अत्र पुस्तके पुस्तकस्था पुस्तके या विद्या अस्ति परहस्तगतं धनम् उदाहरणं एवमेव वदामि रामः आगच्छति हे गोविन्द किञ्चित् धनं ददातु इति वदति अहं ददामि $500 अत्र अस्ति धनं ददामि सः स्वीकरोति गच्छति अहम्
आपणं गच्छामि, किमपि क्रेतुम् इच्छामि, तत्र क्रीणामि, आपणिकः पृच्छति धनं, पश्यामि धनं नास्ति, कुत्र अस्ति? रामाय दत्तवान् अहं, मम समीपे धनं नास्ति। परहस्तगतं धनं, अन्यस्य हस्ते अस्ति धनं, तत् गतं धनं। पुस्तकस्था या विद्या, पुस्तके या विद्या अस्ति, अन्यस्य हस्ते यत् धनमस्ति, सा विद्या अथवा तद्धनं कार्यकाले समुत्पन्ने, यदा आवश्यकं भवति। उदाहरणं, सिरि चिन्तयति, सिरि भवती शालायां कस्मिन् वर्गे पठति? ग्रेड लेवल किम्? ग्रेड लेवल स्कूल मध्ये 8th grade. 8th grade. आर्या? Third grade. Third grade. So आर्या वर्गः अभवत् समाप्तं, सेमेस्टर समाप्तं, academic year ended. School ended. On. He's asking, is your school ended? Yes. अस्तु. सिरि? Almost. Just one. So exam अस्ति इतोपि? So Siri gachati, 8th grade exam. Maybe you're taking algebra 2 or algebra kim? What? Are you taking algebra 2 now in 8th grade? Okay, so algebra 2 examination udaharanam tatra gachati. Algebra 2 pustakam asti, pustake sarvam asti. A plus B whole square kim sarvam asti. परीक्षा भवति, परीक्षायां पुस्तके अस्ति इति चिन्तयति, अत्र नास्ति। सिरि परीक्षां लेखितुं शक्नोति वा? न शक्नोति। पुस्तके या विद्या अस्ति, परीक्षा समये उपयोगः नास्ति तस्य। विद्या अत्र अस्ति, तदा उपयोगः भवति। तथैव धनं, मम धनं रामस्य, एव उदाहरणार्थं वदामि, जोक् रूपेण, राम, अन्यथा मा चिन्तयतु, रामस्य हस्ते मम धनम् अस्ति इति चिन्तयतु। अहम् आपणं गच्छामि, आपणिकः पृच्छति, धनं ददातु इति। धनं नास्ति। यदा वस्तु क्रेतुम् इच्छामः, धनं नास्ति, आपणिकः ददाति वा? तदर्थमेव भारते सर्वत्र आपणेषु किं लिखन्ति? कन्नडभाषायां वयं ते लिखन्ति, श्वः आगच्छतु, नाळे बा इति वदन्ति। कल आओ, हिंदी भाषा किं वदन्ति? तदेव किल? आज नहीं कल इति वदन्ति। तथा तदैव सुभाषितम्। अहं सुभाषितं द्विवारं वदामि, भवन्तः प्रथमवारं शृण्वन्तु, द्वितीयवारं मया सह वदन्तु, अस्तु वा? म्यूट् कुर्वन्तु सर्वे। म्यूट् अभवत् वा? अस्तु। पुस्तकस्था तु या विद्या, पुस्तकस्था तु या विद्या, परहस्तगतं धनं, परहस्तगतं धनं, कार्यकाले समुत्पन्ने, कार्यकाले समुत्पन्ने, न सा विद्या न तद्धनं, न सा विद्या न तद्धनं। पुनः वदामि, शृण्वन्तु इदानीं, मां वदन्तु, शृण्वन्तु। पुस्तकस्था तु या विद्या, परहस्तगतं धनं, कार्यकाले समुत्पन्ने, न सा विद्या न तद्धनम् इति सुभाषितम्। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु क्षम्यताम्, क्षम्यताम्, अहं विस्मृतवान् एव। भगिनी वदतु। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। सम्यक्, अस्तु, पुनः अग्रिमसप्ताहे मिलामः। नमो नमः। तत्र मम प्रवासः भवति, सप्ताहद्वयम् अहमत्र न भवामि। तत्र बाली नगरे, बाली इंडोनेशिया, तत्र अस्माकं संस्कृतभारत्याः युवशिबिरम् अस्ति। यथा फैमिली शिबिरं भवति तथा तत्र गन्तव्यं। तदर्थमेव प्रायः सुमना भगिनी एव चालयेत्।
पश्यामि ततः कर्तुं शक्नोमि वा इति शक्यते चेत् अहमपि आगच्छामि नो चेत् वैफै इश्यू इत्यादिकं तत्र भवेत् तद् भवति चेत् सुमना भगिनी एव तत्र अग्रे नयति तर्हि अभ्यासं कुर्वन्तु अस्तु वा अस्तु मिलामः सर्वे एकवारं केमरा पश्यन्तु फोटो स्वीकुर्मः एकवारं ग्रूप् फोटो प्रेषयामः ये जनाः न आगतवन्तः ते चिन्तयन्तु अस्माकं चित्रं नास्ति अत्र इति सम्यक् पुनः एकवारं एकक्षणम् अत्र योजयामि तत्र एतत् करणीयम् अत्र एतत् कुर्मः पुनः एकवारं सर्वे हसन्तु सम्यक् उत्तमं मिलामः शुभरात्रिः